नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 12तमः श्लोकः अहमत्र पठामि। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। अतः श्लोकस्य पदच्छेदः यदृच्छालाभसन्तुष्टः द्वन्द्वातीतः विमत्सरः समः सिद्धौ असिद्धौ च कृत्वा अपि न निबध्यते। अनन्तरं श्लोकस्य अन्वयः यदृच्छालाभसन्तुष्टः द्वन्द्वातीतः विमत्सरः सिद्धौ च असिद्धौ च समः कृत्वा अपि न निबध्यते। अन्ते श्लोकस्य सारांशश्च अविचारेण लब्धैः सौभाग्यैः तृप्तः सुखदुःखान् शीतोष्णादीन् च अतिक्रान्तः मत्सरबुद्धिरहितः लब्धालब्धौ च यः समः भवति सः कर्म कृत्वा अपि बन्धनं न प्राप्नोति इति भगवान् कृष्णः अर्जुनम् उपदिशति। धन्यवादः।